अहम सायंकाले जय कुमार महोदयस्य मुख्यस्थः अष्टोत्तरशतनामावलिं पूजयति, कृष्णं पूजयति, पूजयामि पूजयामि। कृष्णस्य पूजां कृतवान् आम् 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 श्रीकृष्णस्य। अस्तु, पवमानं पठित्वा अभिषेकं कृतवान्। सम्यक्। हर्ष महोदय, भवती कथम् आचरितवती? अहं सायंकाले गृहं मन्दिरं श्रीकृष्णस्य मूर्तिस्य स्नानं पूजा करोमि। तदनन्तरं मन्दिरम् अलङ्कृत करवाणि। अहं सुत्पञ्जरी पचाम अपचम पस्टेंस राइट अपचम अपचम आई डोंट नो यू नो सुत्पंजरी मीन्स आई हम टेक धाना कोरिएंडर सीड देन अजवाइन पॉपी सीड खसखस जिंजर पाउडर अदरक एंड सुगर एंड लिटिल बिट ऑफ कोकोनट तेषां तेषां मिश्रणं वा तेषां मिश्रणं सो अद्य रात्रि फलानि सुत्पंजरी जलम एंड मेन थिंग क्यूकम्बर काकड़ी देव समक्षम कर्तुं नैवेद्यं धरामि एंड प्रातः परस्व स्वः प्रसादं आरोग्यामि एंड स्वः पायसं पचामि then malpuda I don't know what you call malpuda it's a sweet thing malpuda pachami and tadanantaram puri and mug so tomorrow is a celebration I think that is good enough for Krishna yes abodaya atra eka vyakti एकविंशति विधानानि चतुर्विंशति भोजनानि कृतवन्तः अत्र सर्वे सर्वे मम गृहम् आगच्छन्तु। गायत्री महोदय, भवती कथं कृष्णजन्माष्टमी चीडै देन् दट् व्हाट यू कॉल वेल्लचीडै दट् sweet one that we make muruku then aval poha we make sweet poha and butter is poha and butter navaneetam yeah all this then pay some milk nevidyam karomi puja stotra namavali pujam kritva samyak। कल्पना महोदये, भवत्याः गृहे किं किम् अभवत्? अप्पम् वेल्लशीडे मेड् आफ् राइस् एण्ड् जागरी पोहा बटर् एण्ड् सिम्पल् खीर् पायसम् एण्ड् नारायण मूनु दशकम् पठामि। सम्यक् सम्यक्। नारायणम् 37 38 37 नारायणीयं वा? नारायणीयं देन् भागवतं स्कन्दं चाप्टर् दट् श्लोक 8 श्लोक
दशमस्कन्धस्य तृतीय अध्याये तृतीय अध्याय अष्टमश्लोक अष्टमश्लोकपर्यन्तं वा पर्यन्तं माधवी महोदये भवत्याः गृहे कथमासीत् not much this year mahoday couldn't do this year astu chinta nasti yatha shakti sarve acharanti krishnasya smaranameva tatra visheshah kila vayam tu rangavallim rachayamaha तदनन्तरं कृष्णस्य लघु लघु पादाः गृहे सर्वत्र रचयामः तद्दृष्ट्वा सर्वे चिन्तयन्ति कृष्णः आगतः अत्र इति किल पादानि रचितवती वा आं महोदय अहमपि सर्वत्र पादाः कृष्णस्य पादाः एव सन्ति कृष्णः अस्माकं गृहम् आगतवान् इति भाति कति विधानानि भोजनानि सर्वे कृतवती कोऽपि न हर्ष महोदय वास् दि ओन्ली वन् हू टोल्ड् अहं कलायस्य लड्डुकं पक्तवती न न शी रेप्रेजेण्टेड् एवरीबडी दिस् आल् राइट् मैसूरुपाकं तदनन्तरं चाक्र चक्लि चाक्रलवणभक्ष्यानि तत्सर्वं पक्तवती अस्तु प्रारम्भं कुर्मः वा प्रार्थनां कः करोति अद्य अस्माकं योगेश महोदयः IIM अहमदाबाद् तत्र तस्य एडमिशन् अभवत् इति सन्देशं प्रेषितवान् एवं वा एडमिशन् इन्टु वाट् महोदय into some masters in Sanskrit samskrutasya nasti ayam madhye samskrutasya visaye idanim tu nasti last night only had sent I didn't read the entire message I was also thinking something to do with Sanskrit no I think senior management program. Senior management program. Oh, IIM. Ahmedabad, right? Ahmedabad. Very prestigious. Astu. Prarthanam kaha karoti? Aham karishyami. वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्ध
शक्तिर भवतु मे सदा गुरुर् ब्रह्मा गुरुर् विष्णु गुरुर्देवो महेश्वरः गुरुश्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिसूत्रकारश्च प्रणतोऽस्मि मुनित्रयं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् धन्यवादः महोदय वसुदेवस्तं देवं कंसचाणूरवर्धनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु अस्तु अस्तु युगपुरुषः कृष्णः कलियुगे कलियुगे अस्तु इदानीं पञ्चमी विभक्तिं पठामः वा अद्य तत्र विभागः यदा भवति तदा यः अवधिभूतः भवति तस्य पञ्चमी विभक्तिः भवति अत्र अवधिभूतः इत्युक्ते किम् भिन्नः तस्य विच्छेदनस्य कारणः अवधिभूतः इत्युक्ते दट् विच् इस् दट् विच् स्टेस् देर् विच् इस् नाट् मूविङ्ग् तस्य पञ्चमी विभक्तिः भवति उदाहरणं वृक्षात् पर्णं पतति वृक्षात् तस्य पञ्चमी विभक्तिः तत्र वृक्षः न पतति वृक्षात् पर्णं पतति तदनन्तरं तत्र अभ्यासः दत्तमस्ति गोविन्दस्य गृहे कश्चन कार्यक्रमः आसीत् कार्यक्रमार्थं विभिन्नस्थलेभ्यः विभिन्नाः जनाः आगताः कः कुतः आगतवान् इति अधः निर्दिष्टमस्ति तत् आधारेण वाक्यानि रचयत प्रथमं वाक्यं दत्तमस्ति मैसूरुतः मातुलः आगतवान् अग्रे गायत्री महोदये अमी महोदय अस्ति वा अस्तु गायत्री महोदय You want me to continue the story? No, no. You want me to say the sentence? हाँ, काशी अनुजः इत्यस्ति किल तस्य वाक्यम् पुस्तकं किं महोदय पुस्तकं तत्र मेल् न आगतं वा विभक्तिवल्लरी मैडम कैन यू शेयर द पेजेस ना महोदय नो आई डोंट हैव दैट बुक तत्र यस यस फाइल्स मध्ये अस्ति डाउनलोड कृत्वा एकवारं ओके यू आर नॉट सपोज्ड टू डाउनलोड राइट इट द लोकल सिस्टम डस नॉट अलाउ You can go online and from Vibhakti Vallari page 40 Chaturvimshati Chaturvimshati This is Panchami on the chapter. Panchami Vibhakti.
गोविंदस्य गृहे दट वन ओनली ना आम तत्र कोष्टके मैसूरु मातुलः इति दत्तमस्ति किल तत्र मैसूरुतः मातुलः आगतवान् इति तत् उदाहरणार्थं दत्तवन्तः मैसूरात् मातुलः आगतवान् अग्रिम अग्रिम वाक्यं रचयतु काशी अनुजः इत्यस्ति किल काशीयं नास्ति काशीतः अनुजः आगतवान् तदेव अग्रे I don't have the book, ma'am. I'll have to pass. अस्तु अहं केदार इत्यस्ति स्नेहितः इत्यस्ति महोदय कम अगेन प्लीज केदारनाथ आम केदारतः स्नेहितः ओ केदारतः केदारतः यात्रिकः स्नेहितः ओके केदारतः वयस्यः स्नेहितः आगतवान् हर्ष महोदय आई डोस मद्रास भगिनी ओके मद्रास भगिन्यो आगतवती मद्रास्तः भगिनी आगतवती मद्रास्तः भगिनी आगतवती अग्रे कल्पना महोदय वा हीना महोदय अस्ति वा I don't have the book. तिरुवनन्तपुर अग्रजः. तिरुवनन्तपुरं तः अग्रजः गृहम् आगतवान्. तिरुवनन्तपुरतः अग्रजः आगतवान्. अग्रे कल्पना महोदय पुणेतः अस्ति वा पुणेतः वक्तुं शक्यते पुणेतः भगिनीयः आगतवती आगतवान् भागिनेयः भगिनेयः आगतवान् भागिनेयः भागिनेय पुणेतः भागिनेय आगतवान् भागिनेयः इत्युक्ते कः पुल्लिङ्गः भागिन्या ब्रदर् ब्रदर् नास्ति सिस्टर् भागिनी सिस्टर्स् हस्बेण्ड् सिस्टर्स् हस्बेण्ड् कार्तिक् महोदय कलकत्तातः अनुजा आगतवती अथवा कलकत्तायाः अनुजा आगतवती माधवी महोदय So can we say both Kolkata taha or Kolkata yeah both can we say both ways? Kolkata vaktum shakyate. Kolkata taha Kolkata vaktum shakyate. Yeah. Akaranta strilinga bhavishyati. Akaranta strilinga taha. So Kolkata, I mean that is akaranta strilinga, right? Okay. Yeah. So Kashi is ikaranta strilinga. So I thought we would say Kashyaha. Yeah. Panchami. So can we say both either one Kashi taha or Kashyaya? Vaktum shakyate. Kaliti
Kalati. Adi Shankara. Kaladi, right? Yeah, Kalati Eva. Kaladi, right? That is Kalati Eva. Oh, okay. Kalati Taha Guruhu Agatavan. Hmm. But if I want to say a different form, can I, how do I say that? It's Ikaranta, not Ikaranta. So will it be like Kalityaha something? No, no. Tatra, tatta pullingamba, strilingamba, tad drashtabhyam. So Kaliti is strilingam or Kalati. Pullingam. Pullinga, right? Kalati hi. Okay. So Kalati hi taha guruhu agatavan. Kalati hi taha iti nasti. Kalati taha. Kalati taha. Kalati taha guruhu agatavan. Tatra panchami kalatehe iti bhavishyati. Harehe. Agre? Kalati. Nirmal Mahodaya asti va? Gramatah Pitamah Agatvan. Gramatah Pitamah Agatvan. Agatvan or Gramat Pitamah Agatvan. That's a straightforward. Yeah. Preeti Mahodaya. Hyderabad Taha Mata Mahi Agatavati. Priya Mahodaye. Anyat kim api vaktum shakyate. Atra koshake adhikam na dattam. Atra apadaha tandur. Tad abhinnaha kila. Abhinnaha. Mandirat griham agachati. Or otherwise mandirataha griham agachati. Ramesh Mahodaya. Chhatraha vidyalayatah griham agatavan. Sundari Mahodaya asti va? Aam idani. Mama putri Kumbakonam taha agatavati. Kumbhakonataha agatavati. Agatavati. Mama putri Kumbhakona nagarat agatavati. Kumbhakonat agatavati. Kumbhakonat. Tathapi vaktum shakyate. Astu. Mahodaya, mandiram. Mandiram is napumsakalingam. So will it be mandirat or mandiram? Mandiram taha or tra, napumsakalingam pullingam dvayamapi napumsakalingam tritiya vibhakti onwards tatra samanam eva pullinga iva bhavati rupani. There is no difference in vibhakti rupani from Tritiya Vibhakti onwards. Both are similar. We learn different forms, right? Akarant Pullinga, Ikarant Pullinga. That is there. But from Tritiya Vibhakti onwards, it is Samana Rupam. So akaranta pullinga will follow akaranta ways and ikaranta will follow ikaranta. That's all. Oh, okay, got it. Okay. Vari varini, then va. Only special words will have different forms. But we don't come across regularly. So I can say like pustakam asti, pustakam. Akaranta pullingaha, pustaka shabdaha. Napumsakalingaha. Kintu pustakam pustake pustakani, prathama vibhakti.
द्वितीय विभक्ति पुस्तकम पुस्तके पुस्तकाय पुस्तकाभ्यां पुस्तकेभ्यः पुस्तकात् पुस्तकाभ्यां पुस्तकेभ्यः पुस्तकस्य पुस्तकयोः पुस्तकानां पुस्तके पुस्तकयोः पुस्तकेषु समानं पुल्लिङ्ग एण्ड् नपुंसकलिङ्ग समानमेव इफ यू टेक दधि देन इट विल बी डिफरेंट तदपि हरिशब्दवत् भविष्यति किल तृतीया विभक्ति मूलात् तत्र हरिणा दध्ना किञ्चित् भेदः अस्ति अतः यू टेक शब्द मंजरी कीप एनालाइजिंग देन यू विल अंडरस्टैंड अधिक भेदः नास्ति अस्तु इदानीं गोविंदस्य गृहस्य कार्यक्रमार्थं विविध स्थानतः विविधानि वस्तूनि आनीतानि इदानीं जनाः आगतवन्तः तदनन्तरं वस्तूनि विविधानि वस्तूनि आनीतानि कस्मात् किम् आनीतम् इति अधः निर्दिष्टम् अस्ति तद् आधारेण वाक्यानि रचयत प्रथमवाक्यं दत्तमस्ति आपणतः तण्डुलाः आनीताः इति अग्रे गायत्री महोदये अमी महोदय अस्ति वा विभक्ति विभक्तिवल्लरी यस् वित्तकोशः धनं व्हाट इज वित्तकोशः बैंक सो वित्त कोशात् धनम् आनीताः धनम् आनीतम् आनीतम् धनम् इत्यस्ति किल अतः धनम् आनीतम् आनीतम् हरप्रसाद् महोदय गायत्री महोदय विपणितः शाकाः आनीताः हरप्रसाद् महोदय एकनिमिषं महोदय व्हाट् इस् विपणीय व्हाट् इस् विपणी इस् शॉप ओके हरप्रसाद् महोदय देवालयस्य कैन मेक एनी सेंटेंस आई डोंट नो महोदय करोतु ओके देवालयस्य मालाम आनीतम माला हां माला आनीता माला हाउ अबाउट इफ यू से या माला आनीता ओके देवालयतः माला आनीता देवालयात् माला आनीता अग्रे हर्ष महोदय विपणीय कदलीफलम् आनीतम् कदलीफलम् आनीतम् अत्र विपण्यान् भविष्यति विपणेः भविष्यति मन्ये अथवा विपणीतः इकारान्त भविष्यति इकारान्त विपणी इकारान्त पुल्लिङ्गः किल पुल्लिङ्गः लैक् हरि नो इट् विल् बी लैक् हरि नो
विपणीतः भविष्यति अथवा विपणेः भविष्यति हां विपणेः या लाइक हरि हरि इट्स नॉट पुल्लिंगम इट्स स्त्रीलिंगम विपणीव मतिः मतिः मति शब्दवत्व अस्तु सो इट विल बी विपण्याः अथवा इट कैन बी आल्सो विपणेः आल्सो मति शब्द बोथ यू कैन हैव बोथ आर ओके या अस्तु अग्रे सो इट इज अ स्त्रीलिंग और अ पुल्लिंग विपणि स्त्रीलिंग स्त्रीलिंग ओके मति मति प्रति या मति आई नो सो ये कण अह दोषं वा सो आई हैव टू स्पीक नाउ दोषं वा विपणि ही वो टंकन दोषं वा विपणि विपणि विपणिः इति स्त्रीलिङ्गशब्दमेव अतः स्त्रीलिङ्गरूपमेव तत्र वक्तव्यम् ह्रस्व इकार ओन्लि मति विपणितः अथवा विपण्याः अग्रे हीना महोदय उद्यानातः आम्रपर्णानि आनीतः नो आनीतानि पर्णानि आनीतानि मित्रगृहात् वस्त्रकटाः आनीताः मित्रगृहात् वस्त्रकटाः आनीताः वस्त्रकटाः इत्युक्ते किम् क्लोथ्स् मैट वस्त्रम् कार्पेट् धन्यवाद व्हाट इज इट कार्पेट एरियर अग्रे प्रतिवेशि गृहात् अथवा प्रतिवेशि गृहतः पत्राणि आनीतानि पात्राणि आनीतानि क्षम्यता शाला दीर्घपीठानि शालात् दीर्घपीठात् नास्ति शाला स्त्रीलिङ्ग शालायाः दीर्घपीठानि आनीतानि निर्मल महोदय ग्रामात् कदलीपत्राणि आनीता पत्राणि इत्यस्ति किल अतः आनीतानि ग्रामात् कदलीपत्राणि आनीतानि प्रीति महोदये जलागारात् अथवा जलागारतः जलम् आनीतम् व्हाट इज जलाद्वारा जलागारः व्हाट इज जलागारम् वाटर् स्टोरेज् Oh, some kind of a tank. Okay. Tank pond. Okay. Kshira kendra, kshiram anitani. Anitam. Kshiram anitam. Kshira kendra, kshiram anitam. Ramesh Mahodaya. Apanatah maduram anitam. मधुरम् आनीतम् सुन्दरी महोदये आपणीतः फलानि आनीतवानि आनीतानि
किम आनीतानि फलानि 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 यस्मात् भीतिः भवति तस्य पदस्य पञ्चमी विभक्तिः भवति उदाहरणार्थं व्याघ्रात् जनाः भीताः भवन्ति तत्र भीतेः कारणं किं व्याघ्रः अतः व्याघ्रस्य पञ्चमी विभक्तिः भवति इदानीं भीतिः भावसूचिका नास्ति वा किं महोदय भीतिः भावसूचकः नास्ति वा भावसूचकः भावसूचकः अस्ति अग्रे कः कस्मात् भीतः इति अधः निर्दिष्टमस्ति तदाधारेण वाक्यानि रचयत रावणः रामतः भीतः अस्ति अथवा रामात् भीतः अस्ति महोदय एक प्रश्न अस्ति डस इट मैटर विच फॉर्म वी यूज रामात् वर्सेस रामतः न डस इट मैटर न any particular context where we use one form versus the other tatha evam tatha kimapi nasti mahoday you can use whatever you want mahoday in that case bhiti go to third case also tritiya tritiya nasti mahoday bhitrarthanam bhaya hetu tatra panchami eva सूत्र पाणिनेः सूत्रमस्ति महर्षि पाणिनेः पञ्चमी भयेन इति सूत्रम् अतः पञ्चमी एव आगच्छति तत्र अग्रे कः वदति गायत्री महोदय वा महाराजः एंड शत्रुः शत्रुः महाराजात् भीतः अस्ति गायत्री महोदय चोरः आरक्षकतः भीतिः भीतः अस्ति चोरः आरक्षकः भीतः अस्ति सो यु आर् सेयिङ्ग् द वन् विच् गिव्स् दि फियर् टेक्स् दि फिफ्थ् टेक्स् दि फिफ्थ् आम् महोदय ओके मार्ग ओके व्याघ्रात् हरिण्यः व्याघ्रात् हरिण्यः भीताः सम्यक् महोदय अग्रे हर्ष महोदय मूषकः बिडालात् भीतः अस्ति हीना महोदय सज्जनः दुर्जनात् भीतः अस्ति कल्पना महोदय देवाः राक्षसेभ्यः भीताः सन्ति अथ देवाः राक्षसातः भीताः सन्ति
नवनीत चोर महोदय न श्रूयते ओ एक निमिष इदानीं श्रूयते वा आम श्रूयते नवनीत चोर यशोदायाः भीतः अस्ति एवं वा सत्यं वा यो द ओनली वन फॉर होम ही बोर्ड ही एक्ट्स ही प्रिटेंड्स He pretended. Okay, but yes. still. Gita ha iva. Iva. Yatula, yatula ha. Prakatitava. Gita ha iva. Prakatitava. Prakatitava. Madhavi Mahadaya. Balakaha Vishachaha. Balakaha Vishachaha Gita ha asti. Vishachataha Gita ha asti. निर्मल महोदय सज्जनः दुर्जनतः भीतः अस्ति प्रीति महोदय परीक्षायाः अहं भीता अस्मि किमर्थम् I was thinking she will say Velanya somebody is bhita asti. Bhavaneva bhita. Bhita ha. Bhiti bhavodayata prahodayata ha. Bhavodaya ha. Bhiti bhavodaya ya Velanya. सर्वे कक्षायां सर्वे भीताः अस्तु प्रिया महोदय जनाः चोरतः भीताः अस्ति तत्र चोराः इति बहुवचनम् अस्ति किल चोरेभ्यः जनाः चोरेभ्यः भीताः सन्ति यथा वयं बहुवचनं उपयोगं कर्तुं शक्यते चेत् किं करिष्यामः चोराः अतः इति भविष्यति वा तत्र चोरेभ्यः एव भवति किल चोरेभ्यः एव कृतं कर्तुं चोरातः एवं नास्ति न भवति नास्ति चोरेभ्यः चोरेभ्यः अस्तु अग्रे रमेश महोदय अजाः व्याघ्राः भीताः सन्ति अजाः व्याघ्राः भीताः सन्ति न तत्र व्याघ्रस्य पञ्चमी विभक्ति पञ्चमी विभक्तिः किं भवति अजाः व्याघ्रेभ्यः भीताः भवन्ति सुन्दरी महोदये छात्राः गणित अध्यापिकेभ्यः भीता सन्ति भीताः वक्तं महोदय भवती एव गणित शिक्षकी आसीत् अहमपि भीता अस्मि गणितात् न भीता अस्ति अस्तु यदा रक्षणं भवति तदा यस्मात् रक्षणं प्राप्यते तस्य पञ्चमी विभक्तिः भवति देवः अपायात् मां रक्षितवान् एवमेव विष्णुः मकरः गजेन्द्रः इत्यस्ति विष्णुः मकरतः गजेन्द्रं रक्षितवान् अग्रे राजा शत्रुः जनाः इत्यस्ति अमी महोदये
राजाः शत्रु विल बिकम क्षत्रे सो राजाः क्षत्रे जनाः रक्षितवान् तत्र महोदये राजा हू इज द से हू इज गोइंग टू सेव हियर राजा ओके राजा इज गोइंग टू सेव whom is he saving janaha tatra janan iti raja janan okay rakshayati athava rakshitavan kasmat rakshitavan raja janan kasmat rakshitavan shatri shatrihe shatrutah शत्रुतः बट बट इज इन शत्रोहो गुरु राइट लाइक गुरु सो गुरु एंड शत्रोहो जनान रक्षितवान नो बट फॉर द वर्ड फॉर शत्रु विल बिकम पंचमी शत्रु इज गुरु सो दैट बिकम गुरोहो So it will be Raja, Shatroho, Janan, Rakshitavan. Okay. Agre? Gayatri Mahoday. Ramaha, Ravanataha, Sitam, Rakshitavan. रावणः रावणात् सीतां रक्षितवान् तत्र सीताम् इति द्वितीया विभक्तिः रावणतः अथवा रावणात् इति पञ्चमी अवगतम् अग्रे सीतां द्वितीया विभक्ति राइट हाँ सीताम जनान द्वितीय विभक्ति गजेंद्रम द्वितीय विभक्ति अग्रे प्रसाद कृष्णः अर्जुनम कर्णस्य इक्षुस्य इक्षु इत्युक्ते महोदय इक्षु मीन्स् बाण राइट इक्षु शुगर केन या ओके इक्षु कृष्णः अर्जुनं कर्णस्य इक्षेन अरक्षत् इषु उकारान्तः किल महोदय अतः तस्य उकारान्तस्य पञ्चमी विभक्तिः किं भवति उकार गुरुशब्दमिव गुरोः गुरोः इशोः ओके ओके इशोः कृष्णः अर्जुनं कर्णस्य इशोः अरक्षत् ओके अग्रे हर्ष महोदय जननी अकस्मात् ततः पुत्रं रक्षितवती जननी अकस्मात्तः पुत्रं रक्षितवती अकस्मात्तः वा एक्सीडेंट एक्सीडेंट इत्युक्ते अकस्मात् इति नास्ति
दुर्घटना एवं वक्तुं शक्यते किल जननी दुर्घटनातः दुर्घटनातः आम दुर्घटनातः पुत्रं रक्षितवती आई विल स्पीक देवः कष्टेभ्यः भक्तान् रक्षितवान् रक्षति देवः कष्टेभ्यः कष्टः इस् पुलिङ्ग् या कष्टेभ्यः कष्टेभ्यः भक्तान् रक्षति रक्षति इस् आल्वेस् आरक्षकः चोरातः जनान् रक्षितवान् तत्र आरक्षकाः इति बहुवचनम् अस्ति रक्षितवन्तः आरक्षकः आरक्षकाः चोरातः तत्र चोराः इति बहुवचनम् अस्ति अतः चोरतः इति एकवचने चोरतः इति वक्तुं शक्यते चोरातः इति नास्ति आरक्षकाः चोरेभ्यः जनान् रक्षितवन्तः सम्यक् अग्रे श्रीकृष्णः विदुरः च पाण्डवान् कौरवतः कौरवेभ्यः पाण्डवान् रक्षितवन्तौ इन्द्रः दानवेभ्यः देवां रक्षितवान् कष्टानि विषये कष्टानि ते इज ओके इज इट कष्टाः कष्टेभ्यः देवः कष्टेभ्यः भक्तं रक्षितवान् रक्षयति सर्वदा रक्षति ओके रक्षति महोदय द वर्ड फॉर एक्सीडेंट इज अपघातः अपघातः जनकः वेलन्याः पुत्री रक्षितवान् अपघातः अग्रे कृष्णः सर्वेभ्यः रक्षितवान् रमेश महोदय जननी शिशून् मार्गतः रक्षितवती सुन्दरी महोदय श्रीकृष्णः काल्यात् यादवान् रक्षितवान् श्रीकृष्णः कालियतः कालियात् यादवान् रक्षितवान् अग्रे बहिः आरभ्य ऋते पूर्वं परः इत्येतेषां शब्दानां प्रयोगे अपि पञ्चमी विभक्तिः भवति बहिः आं महोदय बहिः आरभ्य ऋते पूर्वं परः इत्येतेषां शब्दानां प्रयोगे पञ्चमी विभक्तिः भवति सः गृहात् बहिः गतवान् अथवा गृहतः बहिः गतवान्
इट्स नॉट द गृहात् बहिः अथवा गृहात् गुरुवासरतः आरभ्य मम ज्वरः गुरुवासरात् आरभ्य मम ज्वरः इत्यपि वक्तुं शक्यते तदनन्तरं देवात् ऋते कः भक्तं रक्षेत् What do you mean by rute? Devam vina. Kaha bhaktam. Bhaktasya rakshanam karoti. Only God can protect a devotee. Does rute also mean without? Huh? If I had to understand it with a word in English. Hmm. What would be the closest word? Is it Ruti. Other than, I think. Other than, okay. Sayankalat purvam bhavata agantavyam. Sayankalat purvam bhavata agantavyam. Vaishakha chaitrat Paraha. Next is his younger, you can say. When you say this Saha Lakshmanaha Ramat Paraha. Lakshmana is next to Rama. Younger. So this comes after this. When you say Vaishakaha Chaitrat Paraha, that means Vaishakhamasam Masaha Chaitra Masat Anantaram Agachati Iti Artha. Avagatam Idani Avarane Dattanam Shabdanam Uchitaihi Panchamyantarupaihi Riktasthalani Purayata. देवालयतः बहिः भक्ताः सन्ति अग्रे अमी महोदये किमर्थं जनाः कार्यालयात् बहिः स्थिताः दृश्यन्ते किमर्थं जनाः कार्यालयात् बहिः स्थिताः दृश्यन्ते गायत्री महोदय सप्ताहतः आरभ्य छात्र संख्या न्यूना अस्ति न्यूना अस्ति लेस महोदय कैन यू गिव मी द वर्ड्स इन द आवर्णनम पठनम इज इन द ब्रैकेट्स Okay. okay, that you have to use the panchami for okay. Yeah. Purvam. Purvam. Bhavan. Patanat. Purvam. Adhyanam asti. पठनाद् अनन्तरम् अपि अस्तु हर्ष महोदय पण्डितः अस्ति महोदय न तस्य विषये न वदामि हरप्रसाद् महोदयस्य विषये न मम विषये वदामि हर्ष महोदय गुरुवासरात् गुरुवासरः बुधवासरात् परः आरक्षात् कृते दृष्टं नहि गृहीतं कः शक्रु यात्
शक्नुयात् आरक्षकतः आरक्षकादृते तुष्टं निग्रहीतुं कः शक्नुयात् ओके आई गॉट इट एक्सेप्टिंग फॉर आरक्षक हु कैन कंट्रोल दुष्ट उत्थानतः परं भवति देवं नमस्करोतु आरक्षकात् ऋते दुष्टं तदभवत् अग्रिम तदभवत् वा अस्तु ऋते वा ऋते अस्तु ऋते भवान् भवते एकनिमिषं भवान् शब्दस्य विभक्ति किं भविष्यति इदानीं भवतः धन्यवादः भवतः एव ऋते भवतः अन्यः कोऽपि एवं न उक्तवान् भवान् शब्दः अग्रिमे किं महोदय भवान् अहम् उक्तवान् महोदय ऋते भवतः अन्यः कोऽपि एवं न उक्तवान् अग्रिमसङ्ख्या अपि अहमेव वदिष्यामि वा अथवा न माधवी महोदय एव मूषकस्य बिलन्तः बिलतः बिलतः मूषकस्य बिलतः बहिः मार्जारः स्थितः अस्ति निर्मल महोदय सूर्योदयात् आरभ्य कृषिकः कार्यं करोति सूर्योदयात् आरभ्य कृषिकः कार्यं करोति सूर्योदयतः वक्तुं शक्यते अस्यां क्रीडायां यः रेखायाः अथवा रेखातः बहिः गच्छति सः बाह्यः भवति भवान् शयनात् पूर्वं संस्कृतं पाठं पठतु सकृत् संस्कृतं नास्ति तत्र भवान् शयनात् पूर्वं सकृत् सकृत् मीन्स् सम्यक् भवान् शयनात् पूर्वं सकृत् पाठं पठतु रमेश महोदय आषाढः ज्येष्ठात् परः सुन्दरी महोदय महोदय ऐ विल् स्किप् ऐ मिस् द लेसन् बिकास् आफ् कनेक्षन् प्राब्लम् ओ एवं वा अन्यत् किमपि वक्तुं शक्यते कार्तिक् महोदय भवानेव वदतु उपदेशस्य अस्ति किल उपदेशस्य श्रवणात् उपदेशस्य श्रवणात् परं मम खेदः अपगतः आपणात् बहिः कानिचन वस्तूनि पतितानि सन्ति I have an electronic copy and the print is not clear. So that's why. Astu, chinta nasti. Agre. Can I say? Huh?
संस्कृत ज्ञानात् परम परीक्षां भवति ज्ञानात् परम नास्ति परीक्षा कदा भवति पठनाद अनन्तरं अस्तु अत्र पञ्चमी विभक्त्यन्तानि रूपाणि दत्तानि कोष्टके अकारान्तः बालात् बालेभ्यः नपुंसकलिङ्गे पुस्तकात् पुस्तकेभ्यः आकारान्तः इत्युक्ते बालायाः बालाभ्यः इकारान्तः इकारान्तपुल्लिङ्गः हरेः हरिभ्यः स्त्रीलिङ्गे मतेः मतिभ्यः नपुंसकलिङ्गे दध्नः दधिभ्यः ईकारान्तस्त्रीलिङ्गे गौर्याः गौरीभ्यः उकारान्तपुल्लिङ्गे गुरोः गुरुभ्यः स्त्रीलिङ्गे धेनोः धेनुभ्यः नपुंसकलिङ्गे मधुनः मधुभ्यः तदनन्तरं ऋकारान्तपुल्लिङ्गः पितृशब्दः तत्र पितुः पितृभ्यः स्त्रीलिङ्गे मातुः मातृभ्यः कर्तुः कर्तृभ्यः कर्तृशब्दः तस्य इदानीं सेवकः तस्य पञ्चमी विभक्तिरूपाणि वक्तव्यं सेवकात् सेवकेभ्यः एवं गृहं गृहस्य पञ्चमी विभक्तिरूपाणि वदतु अमी महोदय Sorry, Haripriya ji, I did not understand the question. Only you have to say only ekavachanam, dvivachanam and bahuvachanam. Tatra dvivachanam api na dattam, ekavachanam and bahuvachanam. Of which word? Sevakaha? Griham, griha, griha shabdasya. Griha, so gruhat and hebhyaha. Gayatri mahode. गायत्री महोदय नास्ति वा हरप्रसाद महोदय यू वांट टू कंस्ट्रक्ट इन ऑल द थ्री वचनस न न एकवचनं बहुवचनं वक्तव्यं जलपात शब्दः व्हाट शब्द जलपातः ओ जलपातः जलपातात् जलं पतति हा तत्र वाक्यं न वक्तव्यं महोदय केवलम् एकवचनं बहुवचनं जलपातशब्दस्य एकवचनं बहुवचनं वक्तव्यं जलपातात् जलपातेभ्यः गायत्री महोदय वदतु अङ्कनी अङ्कन्याः अङ्कन्येभ्यः अङ्कनीभ्यः अङ्कनीभ्यः हीना महोदय इट् विल् बि तिथि तिथि विल् बि स्त्रीलिङ्ग् लैक् मति सो मते मतेः भूमिः भूमे भूमिभ्यः भूमेभ्यः वा भूमिभ्यः भूमिभ्यः हरि भूमिशब्दः स्त्रीलिङ्गशब्दः भूमिः इकारान्त पुल्लिङ्ग अल्ल वा न ओके स्त्रीलिङ्ग शब्दः एव भूमिः भूमि देन् भूमे भूमिभ्यः भूमिः मतेः एव मते भूमे भूमिभ्यः
दुहिताभ्यः अग्रे What is the next word? Tanu. Like guru. Tani. Huh? Is it like guru? Tanu. Huh. Tanu is body. Strilinga or Tanu. Pullingam. Pullinga shabda hai eva. पुल्लिंग शब्द तनु तनेह नास्ति तनोः उकारान्त किल तनोः गुरोः तनोः तनुभ्यः धन्यवादः महोदय तनु निर्मल महोदय श्रोतृशब्दः ओके ऋकारान्तशब्दः अतः श्रोतृ ऋकारान्त पितृशब्दम् अस्ति किल ऋकारान्त कर्तृशब्दम् एवं श्रोतुः श्रोतुः श्रोतृभ्यः श्रोतृभ्यः श्रोता श्रोतारौ श्रोतारः एवं प्रथमा विभक्तिरूपाणि अग्रे नटी नटी नट्याः नटीभ्यः सम्पत्तिः सम्पत्तिः सम्पत्तेः सम्पत्तिभ्यः सम्पत्तिभ्यः वाट् विभक्ति वाट् वचन लिङ्ग इस् दट् इकारान्तपुल्लिङ्ग सम्पत्तिः वा संपत्तिः पुल्लिङ्गम् इट् इस् स्त्रीलिङ्ग नो स्त्रीलिङ्ग नो इट् इस् संपत्तिः संपत्तिः स्त्रीलिङ्ग एकारं मति मति शब्दः बट हरि एंड मति बिकम सेम राइट आफ्टर अ सर्टेन विभक्ति हां फॉलो सेम सो इट कैन बी आइदर अस्तु शाखा कः वदति इदानीं शाखायाः शाखेभ्यः शाखायाः शाखेभ्यः शाखयोः शाखाभ्यः शाखाभ्यः नेता लाइक पिता ऋकारान्तः एव नेतृ श्रोतृ नेतृ नेताभ्यः नेतुः नेतुः नेतृभ्यः अस्तु अग्रे आवरणे दत्तानां पदानां पञ्चम्यन्तेन एकवचनरूपेण रिक्तस्थलं पूरयत सः ग्रामात् आगतवान् एवमेव अमी महोदय वा इदानीं छात्राः शिक्षकः भीताः न भवन्ति शिक्षकात् भीताः न भवन्ति इदानीन्तनाः छात्राः दीस् डेस् स्टूडेण्ट्स् दीस् डेस् दे आर् नाट् अफ्रेड् आफ् द टीचर्स् नाट् लैक् अस्
Sattu. Bruhatta. Kashtamasti. Agre. Shanmukaha Ganapatitaha Purvaha. Ganapatiyat Purvaha. Ganapatehe va? Ganapatehe Purvaha. Agre. Mahodaya Krupya Avarna Shabdaha Dadatu. Vanaraha Shakha Patitavan. Vanaraha Shakha Patitavan. Vanaraha Shakat. Shakatva Shakha Akaranta Strilinga Shabdaha. Shakha. Vanaraha Shakayaha Patati. Patitavan. Patitavan. Yeah. Harshamad. Ekam Vakyam. Balaha Jantuhu Bhitaha Bhavanti. Balaha Jantu Taha Jantuhu Ukaranga Kila Jantuhu Jantuhu Bhavanti. Balaha Jantoh Bhitaha Bhavanti. Jantuhu Ukarantaha Ataha Guru Shabdavat. Jantoh. Agre. I can speak. Bhumehe Sasyani Udbhavanti. Agre. Ta Sakyaha Rute Anyehe Saha Vartalapam Karoti. Na Karoti. Vartalapam Na Karoti. Agre. Surilaha Kashyaha Agatavan Asti. Agre. Tasya Putraha Duhita. Duhita tadapi rikaranta shabdaha eva duhitru shabdaha duhitru tasya putraha duhitru paraha na panchami vibhakti kim bhavati matru shabdasya oh pitru like pitru pitru matru tat sarvam samanameva tatra panchami paraha Duhitruhu? Duhituhu. Duhituhu paraha. Tasya putraha duhituhu paraha. Duhituhu paraha. Agre. Nirmal. Haan. Netuhu rite karyakartarah nirutsahinah bhavanti. Kasya rite? Netu. Netuhu. Netru shabda. Rukarantaha eva. Ataha netuhu rute karyakartaraha nirutsahinaha bhavanti. Without the leader. Is this striling word or pulling word? The netaha? Netru shabda. Rukaranta pullingaha. Okay. Agree. Mahode dashamam vakyam abhavatva. Asti. Jani. Bhavan brahmatah athva brahmat muktah bhavatu. Panchoho vastrani patanti. Iti mahode prathame
भवान वेलन्यात मुक्तः भवतु भवति भवति वेलन्या मुक्ता भवतु मुक्ता भवति चेत् पतति किल अस्तु प्रिया महोदय वदतु हरिप्रिया जी the words that we did earlier where we had to do ekvachan and bahuvachan I out on two words one is tithi hi one is duhita duhita is just like rama shabda but no duhita is like pitru matra shabda okay and what is tithi hi it's just like hari hi Tithihi is like mati shabda. Okay. Mati shabda, strilinga shabda. Thank you. Agree. Priya Mahadev. So what is the dhatu of duhita? Duhitru shabda. Okay. Rukaranta shabda. Atra ashuddha buktava, duhita yaha buktava nikvaram. प्रिया महोदये रज्जोः वस्त्राणि पतन्ति रज्जोः रज्जु शब्दः उकारान्तः अतः रज्जोः अग्रे Raju is Striling, no? Aam. So it will be like a matru? No, no. Ukaranta hakila. Ukaranta. Dhenuhu. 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 Rajuhu. Tadanantaram. Anyat kimasti. Ukaranta. So it will be Dhenuhu. It will be Rajuhu. रज्जो अग्रे रमेश महोदय अन्यत् किमपि वक्तुं शक्यते अत्र लक्ष्मणः रामात् परम् सुन्दरी महोदये सुन्दरी महोदये नास्ति वा आवरणे दत्तानां पदानां पञ्चमी बहुवचनान्त्रेण रूपेण रिक्तस्थानानि पूरयत अमी महोदये हरिप्रिया जी केन आई आस्क यू क्वेश्चन अबाउट रज्जो रज्जु शब्दः रज्जु शब्द इज लाइक धेनुः राइट धेनवाः एंड धेनुभ्यः So if we use Rajju, it will be Rajjavaha. Rajjavaha. Rajjuhu, Rajju, Rajjavaha. Rajjavaha. Okay. Yeah. I had written Rajjuhu. That was my mistake. Okay. Now, Samskar Yukta Shikshanam. So, I don't understand this word. What is this? See, samskara yukta shikshanam. Teaching with values. Okay. Dushta santati samajam rakshati. Samskara yukta shikshanam samajam rakshati. Kena rakshati? Kasmat rakshati? So that will become like harihi word. Harihi. So that will become dushta santatehe. Dushta santatehe. Samajam rakshati. Athava dushta santati taha. Samajam rakshati. Dushta santa? Santatihi.
Santatihi. Yeah, so what you said, another form of it, right? Santatitaha. We have already used it, no? But the easy way. But isn't it a e ending word? So taha can be used wherever you want in Panchami. But when you want to use the Panchami Vibhakti only, then Santatehe. Okay. Santataha or Santatehe? Santatitaha. Santatitaha. Athava Santatehe. What? Agre. Gayatri Mahode. Gayatri Mahoday Nasti, agre. I forgot what you said, Mahoday. Could you please repeat it for me? Yeah. What is the, what is for Panchami? Aha. Aha, we can use in all the... Correct. Correct. I got that. Now, what is the question? Is it in our whatever the word in brackets used there? Yes, yes. Okay. Karmakaraha. Bracket. It is given. Karyalaya. Bahihi sthitavantaha santi. Oh, karmakaraha. Karyalayat bahihi asti. Karyalayat bahihi asti. Bahihi sthitavantah. Karmakarah asti. Yeah. Sthitavantah. Agree. Shall I say, ma? Which one? Last exercise in this. Okay. Tunarisha. Tunarisha taha kinchit trunarisha taha kinchit trunam anaya. Trunarashiyo kinchit trunam Rashe. Kinchi Trinam Anaya. Agree. Ekam Vakyam. Mataraha. Shishuhu. Kshirakupim Svikritavatyaha. Shirakupi is that milk bottle. Shirakupi. Feeding bottle. Mataraha. Shishoho. Shirakupim. Svikrita Vatya. Agree. Ina Mahoday? Yeah. Any from the last exercise, no? Gudicharaha Maharaja Vya Vitaha Abhavan. Maharajat Vitaha Abhavan. And if it is Bahuvachan, Maharaja Vya. I literally sat there and I'm trying like the three F. Agree. Pautribhyah rute mata mahi karyakram na gachati. Pautri. Pautribhyah
वृत्ते मातामही कार्यक्रम न गच्छति कार्यक्रमम न गच्छति अग्रे कार्तिक महोदय धनेभ्यः दद्ने उत्तमं नवनीतं प्राप्नुमः घनेभ्यः दद्ने दद्नः उत् घनेभ्यः दद्नः उत्तमं नवनीतं प्राप्नुमः दद्नः दद्नः रामः रामः विभीषणं दुष्टभ्रातात् रक्षितवान् भ्रातृ शब्दः ऋकारान्तः ओ भ्रातृ रामः विभीषणं दुष्टभ्रातुः रक्षितवान् अग्रे कर्मकराः कार्यालयात् बहिः स्थितवन्तः सन्ति कार्यालयात् अग्रे प्रीति महोदय अहिः इज लाइक स्नेक स्नेक त्रिलिंगम वा महोदय अहिः हरि हरि शब्द पुल्लिंगम नो इट इज शत्रु नो हरिः मीन्स शत्रु हरि नास्ति अहि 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 पुल्लिंगम अस्ति पुल्लिंगम एव सर्प शब्द समानम अहि पुल्लिंगम एव खलु हां अस्तु अहे हे जनाः भीताः आई डिड नॉट फॉलो द मीनिंग व्हाट इज अहि अहि इज स्नेक अहि तुंडिकः स्नेक चार्मर Even if it is Trilinga, it's the same. It's going to be the same same form, right? Form will be the same, but just but that. But we should know that. Important to know this. Agree. Oh, definitely, yeah. Agree? Mahodaya, how do I say Ranju Sarpat Bhita, like thinking that your rope is a snake that you are scared raju sarpa bidha raju saha raju sarpat bhi rajum sarpamiti chintaitva bhita oh raju रज्जोः वा पञ्चमी विभक्ति महोदय रज्जोः सर्पः इति भीत सर्पो सर्पः इति किञ्चित् क्लिष्टमस्ति इदानीं मास्तु अग्रे रमेश महोदय नास्ति महोदय नास्ति वा सुन्दरी महोदय सापि गतवती सापि गतवती अस्तु इदानीं समापय समयः अभवत् समापयामः ओम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 हरि ओम धन्यवाद धन्यवाद